ഓം നമോ ഭഗവതേ വാസുദേവായ. ഓം ശ്രീകൃഷ്ണ പരമാത്മനേ നമഃ. ശ്രീമദ് ഭാഗവതം തൃതീയ സ്കന്ധത്തിൽ മൂന്നാം അധ്യായം. അഥ തൃതീയോऽധ്യായः. ഉദ്ധവ ഉവാച തതഃ स आगत्य पुरं स्वपित्रोश्चिकीर्षयाशं बलदेवसंयुधां निपात्य तुङ्गाद्रिपुयूधनाथं कदं व्यगर्ष विसुमोजसौर्व्यां सान्दीपने सकृत्प्रोक्तं ब्रह्मादित्यः सविस्तरं तस्मै प्रादाद्वरं पुत्रं मृदं पञ्चजनोदरात् समाहुदा भीष्मककन्यया ये श्रियः सवर्णेन बुभूषयैषां गन्धर्ववृत्त्यामिषदं स्वभागं जक्रे पदं मूर्ध्नि ददः सुपर्णः ककुत्मदो विद्धनसोदमित्वा स्वयंवरे नाग्नजिदीमुवाह तद्भग्नमानानभिगृध्य त्वज्ञान् जघ्नेक्षतशस्त्रभृतः स्वशस्त्रैः प्रियं प्रभुर्ग्राम्य इव प्रियाया विद्युत्सुरार्चद्युतरुं यदर्थे वज्राद्रवत्तं सकणोरुषान्ध क्रीडामृगो नूनमयं वधूनां सुतं मृदेघं वपुषाग्रसन्दं दृष्ट्वा सुनाभोन्मथितं धरित्र्याम् आमन्त्रितस्तत्तनयाय शेषं दत्त्वा तदन्तः पुरमाविवेश तत्रागतास्ता नरदेवकन्या कुजेन दृष्ट्वा हरिमार्तबन्धुम् उत्थाय सद्यो जगृहु प्रकर्ष व्रीडानुरागप्रहितावलोकैः आसम्मुहूर्त एकस्मिन् नानागारेषु योषितां सवितं जगृहे पाणीन् अनिरूपस्वमायया तास्वपत्यान्यजनयन् आत्मतुल्यानि सर्वदा एकैकस्यां दश दश प्रकृतेर्विबुभूषया कालमागधसाल्वादीननीगैरुन्धतः पुरम् अजीघन स्वयं दिव्यं स्वपुंसां तेज आदिशद शम्बरं द्विविधं बाणं मुरं वल्लुलमेव च अन्याश्च नन्दभक्त्रादीन् अवधीत् कांश्च घातयद अथ ते भ्रातृपुत्राणां पक्षयोपदितान् नृपान् चचाल भूकुरुक्षेत्रं येषामापददम्बलैः सकर्णदुःशासनसौबलानां कुमन्त्रपागेन हतश्रियायुषं सुयोधनं सानुचरं शयानं भग्रोर्मुर्व्यां न ननन्द पश्यन् कियान् भुवोऽयं क्षपितोरुभारो यद्रोणभीष्मार्जुन भीममूलैः अष्टादशक्षौर्ग्निगोमदंशै आस्ते बलं दुर्विषकं यदूनां मिथो यदैषां भविता विवादो मध्वामता ताम्रविलोचनानां नैषां वधोपाय इयानतोऽन्यो मय्युध्यतेन्दर्ददधे स्वयं स्माम् एवं सञ्चिन्त्य भगवान् स्वराज्ये स्थाप्य धर्मजं नन्दयामास सुहृदः साधूनां वर्त्मदर्शयन् उत्तरायां धृतः पूरोर्वंशः साध्वभिमन्युना स वै द्रौण्यस्त्रसंच्छिन्ना पुनर्भगवदा धृतः अयाजयद्धर्मसुदम् अश्वमेधैस्त्रिभिर्विभो सोऽभीक्ष्मामनुजैरक्षन् रेमे कृष्णमनुव्रतः भगवानपि विश्वात्मा लोकवेदपथानुगा कामान् सृषेवे द्वार्वत्याम् असक्तः साङ्ख्यमास्थितः स्निग्धस्मितावलोकेन वाचा पीयूषकल्पया चरित्रेणानवद्येन श्रीनिकेतेन चात्मना इमं लोकममुं चैव रमयन् सुतरां यदोन् रेमे क्षणदया दत्त क्षणस्त्री क्षणसौहृदः सस्यैवं रममाणस्य संवत्सरगणान् बहून् गृहमेधेषु योगेषु विरागः समजायत दैवाधीनेषु कामेषु दैवाधीनः स्वयं पुमान् को विस्रम्भेदयोगेन योगेश्वरमनोरथः पुर्यां कदाचित् क्रीडद्भिर्यदुभोजकुमारकैः कोऽपि तामुनयश्ये भगवन्मदकोविदाः ततः कतिपयैर्मासे वृष्णिभोजन्धगादया ययुप्रभासं संहृष्टा रथैर्देव विमोहिताः तत्र स्नात्वा पितॄन् देवान् ऋषींश्चैव तदम्भसा तर्पयित्वाथ विप्रेभ्यो गावो बहुगुणा ददुः हिरण्यं रजतं शय्यां वासां सजनकम्बलान् यानं रथानिभान् कन्यां धरां वृत्तिकरीमपि अन्नं चोरुरसं तेभ्यो दत्त्वा भगवदर्पणं गोविप्रार्था सवशूरा प्रणेमुर्भुवि मूर्धभिः। हरिः ओं तत्सत्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे पितरुद्धवसंवादे तृतीयोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।